श्री गुरुभ्यो नमः। ओम श्री गुरुभ्यो नमः। ओम श्री गुरुभ्यो नमः। शरीरं सुरूपं तथा वा कलत्रं यशश्चारुचित्रं धनं मेरुतुल्यं मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे ततत् किं ततत् किं ततत् किं ततत् किम् कलत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धव सर्वमेतत्ते जातम् मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे ततत् किं ततत् किं ततत् किं ततत् किम् षडङ्गादिवेदो मुखे शास्त्रविद्या कवित्वादिगद्यं सुपथ्यं करोते मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे ततत् किं ततत् किं ततत् किं ततत् किम् विदेशेषु मान्य स्वदेशेषु धन्य सदाचारवृत्तेषु मत्तो न चान्य मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे ततत् किं ततत् किं ततत् किं ततत् किम् क्षमामण्डले भूपभूपालवृन्दे सदा सेवितं यस्य पादारविन्दम् मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे ततत् किं ततत् किं ततत् किं ततत् किम् यशो मे गतं दिक्षु दानप्रताप जगद्वस्तु सर्वं करे यत्प्रसादात् मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे ततत् किं ततत् किं ततत् किं ततत् किम् न भोगे न योगे न वा वाजिराजौ न कान्तामुखे नैव वृत्तेषु चित्तम् मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे ततत् किं ततत् किं ततत् किं ततत् किम् अरण्ये न वा स्वस्य गेहेन कार्ये न देहे मनो वर्तते मे त्वनर्घ्ये मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे ततत् किं ततत् किं ततत् किं ततत् किम् गुरुरष्टकं यः पठेत् पुण्यदेही यतिर्भूपतिर्ब्रह्मचारी च गेही लभेद्वाञ्छितार्थं पदं ब्रह्मसंज्ञम् गुरोरुक्तवाक्ये मनो यस्य लग्नम्। ओम श्री गुरुभ्यो नमः। ओम श्री गुरुभ्यो नमः। ओम श्री गुरुभ्यो नमः।